नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुद्गल। प्रधानमन्त्रिणा नरेन्द्र मोदिना नवदिल्ल्यां ब्रिक्स विदेशमन्त्रिमण्डलस्य विदेशमन्त्रिभिः सह मेलनं कृतम्। रूस देशस्य विदेशमन्त्री सर्गेई लावरोवः, ईरान देशस्य विदेशमन्त्री अब्बास अराघची, दक्षिण अफ्रीका देशस्य विदेशमन्त्री रोनाल्ड लामोला, ब्राजील देशस्य विदेशमन्त्री माउरो वियेरा इत्यादयः ह्यः प्रधानमन्त्रिणा नरेन्द्र मोदिना सह मिलितवन्तः। इदम् उपवेशनं नवदिल्ल्यां प्रचलिते ब्रिक्स विदेशमन्त्रिमण्डलस्य सम्मेलनानन्तरम् अभवत्। ततः पूर्वं विदेशमन्त्री डॉक्टर एस जयशंकरः स्वस्य प्रारम्भिकभाषणे उक्तवान् यत् वैश्विकव्यवस्थायाः केन्द्रस्थाने शान्तिः सुरक्षा च अस्ति। सः अवदत् यत् अद्यतनीयाः संघर्षाः केवलं संवादस्य कूटनीतेः च महत्त्वं प्रदर्शयन्ति। अद्य अबुधाबी नगरे यदा प्रधानमन्त्रिणः नरेन्द्र मोदिनः यूएई देशस्य राष्ट्रपतिना शेख मोहम्मद बिन जायद अल नाह्यान इत्यनेन सह मेलनं भविष्यति, तदा भारत यूएई देशयोः मध्ये दृढं सहभागित्वम् अग्रिमस्तरे नेतुं सज्जता अस्ति। उभौ नेतारौ समग्र सामरिक सहभागित्वस्य पूर्णव्याप्तिः समीक्षितवन्तौ, तथा च अनेकेषां महत्त्वपूर्णानां सन्देहे आदानप्रदानस्य साक्षीभूतौ। औपचारिक सामरिक रक्षा सहभागितायाः कृते कार्यं कर्तुम् आशयपत्रम् एव सर्वाधिकं परिणामात्मकम् आसीत्, यत् द्वैपाक्षिक सुरक्षा सम्बन्धेषु प्रमुखं सोपानम् आसीत्। 10 दिनानि यावत् प्रचलितम् उच्चनाटकीयताम् उत्कण्ठां च समाप्य कांग्रेस-दलेन ह्यः वी.डी. सतीशन् इत्यस्य नाम केरलं राज्यस्य नूतन मुख्यमन्त्रिरूपेण घोषितम्। एषा घोषणा नवदिल्ल्यां वार्ताहरसम्मेलने कांग्रेस नेतारः अजय माकनः, मुकुल वासनिकः, दीपा दासमुन्सी इत्येताः कृतवन्तः। घोषणया सह कांग्रेस नेतृत्वे यूडीएफ राज्यस्य सर्वकारस्य निर्माणं कर्तुं प्रवर्तयिष्यति, येन पक्षे द्वन्द्वः समाप्तः। केन्द्रीय गृहमन्त्री अमित शाहः अवदत् यत् एनडीआरएफ इति राष्ट्रिय आपत् प्रतिक्रिया बलेन 20 वर्षाणाम् अल्पावधौ सम्पूर्णे देशे 40,100 कोटि जनानां विश्वासम् अर्जितम्। गृहमन्त्रिणा अधोरेखितं यत् यत्र एनडीआरएफ दलस्य कर्मचारिणः सम्पूर्णे विश्वे गतवन्तः, तत्र ते जनानां प्रेमं विश्वासम् अर्जितवन्तः। भारतस्य निर्वाचन आयोगेन विशेष पुनरीक्षण संशोधनस्य SIR इत्यस्य तृतीयचरणस्य घोषणा कृता, यत् 16 राज्येषु 3 केन्द्रशासितप्रदेशेषु च चरणबद्धरूपेण सञ्चालितं भविष्यति। अस्मिन् चरणे आन्ध्रप्रदेशः, अरुणाचलप्रदेशः, हरियाणा, झारखण्डः, कर्णाटकः, महाराष्ट्रः, मणिपुरः, मेघालयः, मिजोरमः, नागालैंडः, ओडिशा, पंजाबः, सिक्किमः, त्रिपुरा, तेलंगाना, उत्तराखण्ड इति सम्मिलितानि सन्ति। दिल्ली, चंडीगढ़, दादरा नगर हवेली, दमन दीवः इत्येतेषां केन्द्रशासितप्रदेशाः सन्ति। मतदातृसूची संशोधन प्रक्रियायाम् एतत् महत्त्वपूर्णं सोपानम् अस्ति, यस्य उद्देश्यं सम्पूर्णे देशे स्पष्टं यथार्थं च मतदातृसूचीं सुनिश्चेतुं भवति। अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्पेण चीन देशस्य राष्ट्रपतिना शी जिनपिंग इत्यनेन सह बीजिंग नगरे वार्तालापः अभवत्। ह्यः व्यापारस्य, तन्त्रज्ञानस्य, क्षेत्रीय सुरक्षायाः च विषये उद्विग्नतायाः मध्येपि उभौ नेतारौ परस्पर विरोधस्य विषये, सहकारस्य विषये अवधानं दत्तवन्तौ। द्वितीय राष्ट्रपति कार्यकाले ट्रम्पस्य चीन देशस्य एतत् प्रथमं भ्रमणम् अस्ति। व्हाइट हाउस इत्यस्य अनुसारम् ऊर्जामुक्तप्रवाहस्य समर्थनाय होर्मुज़ जलसन्धि अवश्यमेव उद्घाटिता भवेत् इति उभौ पक्षौ स्वीकृतवन्तौ।
भारत ऋतुविभागेन पश्चिम मध्यप्रदेशस्य पश्चिम पूर्व राजस्थानस्य गुजरातस्य महाराष्ट्रस्य च केषुचित् भागेषु तीव्र उष्णतरङ्गस्य पूर्वानुमानं प्रकटितम्। दिने कोङ्कण गोवा प्रदेशयोः उष्णार्द्रं ऋतुविभागेन भवितुम् अर्हति। ह्यः उत्तर पूर्व भारतस्य केषुचित् भागेषु अंडमान निकोबार द्वीप समूहेषु केरलम राज्ये माहे प्रदेशे पश्चिम बंग प्रदेशे सिक्किमे तमिलनाडु राज्ये पुदुचेरी प्रदेशे कराईकल प्रदेशे च प्रचंड वृष्टिः भविष्यति इति विभागेन पूर्वानुमानितम्। तटीय कर्णाटकस्य झारखण्डस्य उत्तरान्तरिक कर्णाटकस्य च केषुचित् स्थानेषु वृष्टेः सम्भावना विद्यते इति वार्ताः। धन्यवादाः।